भारतम भारतम अस्माकम देशः वयम सर्वे भारतीयाः परस्परम भ्रात्रो भग्नयश्च अस्माकम देशः प्रारेभ्यो अपि प्रियत्रः अस्य समृद्धौ विविध संस्कृतौ च वयम गौरवम अनुभवाम वयम अस्यः सुयोग्यः अधिकारिणः भवितुं सदैव प्रयत्नं करिष्यामः वयम स्वमाता पित्रः शिक्षकानां गुरुजनानां च सदैव आदरं करिष्यामः तथा सर्वेशः शिष्टतया व्यवहारं करिष्यामः वयम स्वदेशं देशवासिनश्च प्रति विश्वासभाज भवितुं प्रतिज्ञां कुर्म तेषां कल्याणे समृद्धौ च अस्माकं सुखं निहितं अस्ति जयतु भारतम्।